नमस्तिष्ठभ्यो नामभ्यश्च वो नमो नमः सभाभ्यश्च सभावयभ्यश्च वो नमो नमो अश्वेभ्यो अश्वभ्यश्च वो नमः नमः आप्याहरेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च गोहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षवदेभ्यश्च वो नमो नमो व्रातेभ्यो व्रातवदेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः खड्गभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो गन्धभ्यश्च वो नमो नमः रायभ्यः शनिभ्यश्च वो नमो नमः स्वाभ्यश्च बलेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीगण्डाय च नमः कवत्तिरे च व्युत्तकेशाय च नमः सहस्राक्षाय च सरस्वने च नमो गिरिशाय च विविष्टाय च नमो वेदुत्तमाय च केशवदे च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्गीयते च नमो वृद्धाय च संवृद्धये च नमो अग्र्याय च प्रथमाय च नमः आशवेजाय च नमः शीघ्राय च शीघ्राय च नमः ऊर्जाय च संज्ञाय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः